ओम श्री गणेशाय नमः। श्री वेद पुरुषाय नमः। आइए सज्जनों, इस वीडियो पर हम संपूर्ण विष्णु सहस्त्रनाम के पाठ को शुद्धता, स्वर, लय और उच्चारण के साथ सीखेंगे। तो आइए हम वीडियो प्रारंभ करें। श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च शरवशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं। स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्याः पुरुषमव्ययम्। ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं। लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः। परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं। दैवतं देवतानां च भूतानां योऽव्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादि युगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः। भूतकृतभूतभृद्भावो भूतात्मा भूतभावनः। पूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धारुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्तविष्टा स्तविरो ध्रुवः।
अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रेककुग्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविदभानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रः चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशो रमोघा सुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः आतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृधृका महेश्वासो महीभरता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता संधिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषहस्रगवे वाचस्पतिरुदारधेः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वह्निः रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृकोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो चन्द्रांशुर्भास्करद्युतिः अमृताशोद्भवो भानुः शशबिन्दुशिरेस्रः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावरतो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्
इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृता महामहररिद्धिर्वृद्धात्मा महाक्षो गरुणध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धे परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमा क्षमा समीहनः। श्री हरि शरणम। आप सभी को जय श्री राधे जय श्री कृष्णा। अगर आप कर्मकांड पूजा मंत्र विधि स्तोत्र व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। यज्ञयज्ञो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुहृदः सुहृता मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृता वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मकुब्धर्मकृद्धर्मी सदसतक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृदभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जयः सत्यसन्धो दशारहः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृता महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः
वेदाः स्वाङ्गोजितः कृष्णो दृढशङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहस्नुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामासामगः साम निरबाणं भेषजम्भिषका सन्न्यासकृच्छमः शान्तो निष्ठाः शान्तिः परायणं शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्नसंशयः उदीर्णः सर्वतश्चक्षो रनीसा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिषमान्नर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरः शौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्जुवा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सतभूतिः सत्परायणा सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दुर्दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सनातनः एको नैकः सबः कः किं यत तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदे वीरः विषमः शून्यो घृताश्चेरश्चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजित्
छत्रुतापनः न्यग्रो दोदुम्बरो स्वस्थ चाणूरान्ध्रनिषोदनः सहस्रार्चिः सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद भयनाशनः अणुर्बृहत्कृशास्थूलो गुणभृन्निरगुणो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारवृतकथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणाक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्योर्हः प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृतस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डले चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणं दक्षिणाम्बरः दक्षिणः क्षमिणाम्बरः विदवत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः शान्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन जनमादिर् भीमो भीम पराक्रमः अधारनिलयो धाता पुष्पः सह प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाज्ञो यज्ञवाहना यज्ञभृत यज्ञकृत यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्त्यकृत यज्ञगुह्य मन्यमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्द्यके चक्रे सार्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुध ॐ नमः ते इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्या स्यात् श्रोद्रा सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूप्यगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्थो मुच्येतापन्न आपदः दुर्गण्यातिरितरत्याशो पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्
न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखाक्षान्ते श्रीधति स्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। श्री हरि शरणम। आप सभी को जय श्री राधे जय श्री कृष्णा। अगर आप कर्मकांड पूजा मंत्र विधि स्तोत्र व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। द्यौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधेः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वा सयक्षोरगराक्षसं जगदवसे वर्तदेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्प्यते आचार्य प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभोगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद् य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसाहस्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्य सहस्रनामस्तोत्रम्। ओम श्री परमात्मने नमः। तो सज्जनों, यह रहा विष्णु सहस्त्र नाम का पाठ। आशा करते हैं कि यह पाठ आपके लिए उपयोगी साबित होगा। अगर अच्छा लगा है वीडियो तो इसको लाइक करें, कमेंट के माध्यम से अपना सुझाव, अपने हृदय का भाव ज़रूर लिखें और चैनल पर पहली बार आएँ तो इसको सब्सक्राइब अवश्य कर लें कि जो आने वाला वीडियो है आप तक सबसे पहले प्राप्त हो जाए। मिलते हैं किसी अगली नई जानकारी के साथ अगले वीडियो पर। तब तक के लिए जय श्री राधे। आनंद से रहिए, अध्ययन करते रहिए।